श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीविष्णुचित्तकुलनन्दन कल्पवल्ली श्रीरङ्गराज हरिचन्दन योगदृश्य साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणः शरणौ प्रपद्ये वैदेशिकः श्रुतिगिरामपि भूयसीना वर्णेषु माति महिमा नहि मादृशां ते इत्थं विदन्तमपि मां सहसैव गोधे मौनद्रिहो मुखरयन्ति गुणाः त्वदीयाः त्वत्प्रेयसः श्रवणयोरमृतायमाणां तुल्यां त्वदीयमणिनो पुरशिञ्जितानां गोदे त्वमेव जननि त्वदभीष्टवार्हां वाचं प्रसन्नमधुरा मम संविदेहि कृष्णान्वयेन दधति यमुनानुभावं तीर्थैः यथा वदवगाह्य सरस्वतीं ते गोदे विकस्वरधियां भवति कटाक्षात् वाचः स्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाना तन्त्री निनाद मधुरेश गिरां निगुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाह निवहेऽपि सरस्वती त्वं अप्राकृतैरपि रसैः विरजा स्वभावात् गोदापि देवी कमितो ननु नर्मदासी वल्मीकतः श्रवणतो वसुधात्मनस्ते जातो बभूव समुनिः कवि सार्वभौमः गोदे किमद्भुतमिदं यदमि स्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवति वगोदे भक्तिं निजां प्रणयभावनया गृणन्तः उच्चावचैर्विरह सङ्गमजैरुदन्तै शृङ्गारयन्ति हृदयं गुरवः त्वदीयाः मातः समुत्थितवती मधिविष्णुचित्तं
विश्वोपजीव्यम् अमृतम् वचसा दुहाराम् तापच्छिदं हि मरुचेरिव मूर्तिमन्याम् सर्वतः पयोधि दुहितो सहजाम् विदुस्त्वाम् ततस्तुते मधुभिदः स्तुतिलेशवश्यात् कर्णामृतैः स्तुतिशतैः पुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिताः कटाशा परेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथे प्रभृतयोऽपि भवन्ति पुण्याः नागेशयः शयन्ति परिहास गिरसखीनां त्वद्भुक्तमाल्य सुरभीकृतचारुमौळे हित्वा भुजान्तरगतामपि वैजयन्ती पत्युः तवेश्वरिमिथः प्रतिघातलोलाः बर्हातपत्र रुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तरापि मौलिस्रजा तव मुकुन्द किरीटभाजा गोदे भवत्यधरिता खलु वैजयन्ती त्वन्मौलिदामणि विभो शिरसा गृहीते स्वच्छन्द कल्पित सपीतिरस प्रमोदाः मञ्जुस्वना मधुलिहो विदधुः स्वयं ते स्वायौ वरौ कमपि मङ्गलतूर्यघोषौ कमलेन नाभौ वक्षस्थले च कमलास्तन चन्दनेन आमोदितोऽपि निगमैः विभुरङ्ग्रियुग्मे दत्तेन तेन शिरसा तव मौलिमाला परिगृह्य तवोत्तरीयम्।
तस्य दत्तां प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्य सम्पदभिषेक महाधिकारो यं सर्वगन्धैते सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः स्वापि त्वदीय कुटिलालक वासिताभिः धन्ये समस्त जगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्य भरसोभरणेन भूयः इन्दीवरस्रजमिवारदति त्वदीयाणि हाके कराणि बहुमान विलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्य परिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधे रसिकास्त्रिलोके न्यूनाधिकत्वसमता विषयैः विवादैः दुर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिराया नियमैः निगम प्रसूनैः नाथं त्वया कमलया च समेवांसौ मातः शिरं निरविशन् निजमाधिराज्यौ मान्यामनुप्रभृतयोऽपि महीक्षितस्ते रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनोपरिवर्तितं स्यात् सानुकूलः कर्मानुबन्धे फलरानरतस्य भर्तुः स्वातन्त्र्य दुर्व्यसन मर्मभिदानिदानौ रङ्गे तटिर्गुणवतो रमयैव गोरे कृष्णाम्बुदस्य घटिता कृपया सुवृष्ट्या दुर्गत्य दुर्विश विनाश सुधानदीं त्वां सर्तः प्रपद्य शमयत्यचिरेण तापा
अपि मामनुकम्प्यगोदे गोप्त्रियते त्वमसि युक्तमिदं भवत्याः वात्सल्य निर्भरतया जननी कुमारो स्तन्येन वर्धयति दष्टपयोधरापि शतमखमणिनीला चारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्य सिन्धुः हलकविनिहिताभिः स्रग्भिराकृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजा नः विकसित भक्ते रुत्तिता वेंकटेशात् बहुगुण रमणीया वत्ति गोदा स्तुतिव्यः सभवति बहुमान्यः श्रीमतो रंग भर्तु चरण कमल सेवा शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदा